आदौ एतत् समापयामः। अष्टादश पाठस्य अनुवादं समापयामः। अनन्तरं अवशिष्टानां श्लोकानाम् अभ्यासं कुर्मः। तत्र अहं प्रथमं प्रश्नान् प्रदर्शयामि। अनन्तरं निमेषद्वयं भवन्तः उत्तराणि लिखन्तु। अत्र तु भवन्तः जानन्ति एव शब्दाः कथं भवन्ति। तत्र विभक्तिः का विभक्तिः तत्र भवति इति जानीमः एव। तथापि एकवारं वाचयामि शब्दं। कृष्णप्रसाद महोदय। हरि ओम। हरि ओम। अकारान्त पुल्लिंग बालक शब्दः। बालकः, बालकौ, बालकाः। ये बालक, ये बालकौ, ये बालकाः। बालकं, बालकौ, बालकान्। बालकेन, बालकाभ्यां, बालकैः। बालकाय, बालकाभ्यां, बालकेभ्यः। बालकात्, बालकाभ्यां, बालकेभ्यः। बालकस्य, बालकयोः, बालकानां। बालके, बालकयोः, बालकेषु। सम्यक् महोदय, धन्यवादः। धन्यवादः। अमिता भगिनी। राम राम राम। अत्र प्रथमा विभक्तौ एकवचने, द्विवचने, बहुवचने एकैकं वाक्यं वक्तुं शक्नोति वा? बालकाः क्रीडति, बालकः लिखति, बालकौ लिखिताः, बालकाः लिखन्ति। सम्यक्, धन्यवादः। अग्रे शान्ता भगिनी। संबोधनायाः। आम्। हे बालक, अत्र आगच्छ। हे बालकौ, अत्र आगच्छताम्। हे बालकाः, अत्र आगच्छन्तु। सम्यक्। अग्रे प्रवीण महोदय। बालकं, बालकौ, बालकान्। सः बालकं वदति। सः बालकौ वदतः। सः बालकौ वदति, वदतः, वदन्ति। नो आम्, परन्तु कर्ता एकः एव खलु, सः इति। हाँ हाँ। तौ बालकौ वदतः, ते बालकान् वदन्ति। आम्, अस्तु। ज्योतिलक्ष्मी भगिनी। नमस्ते भगिनी। नमस्ते। तृतीया विभक्ति। आम्। जननी बालकेन सह प्रभाते विद्यालयं गच्छति। बालकः जननी बालकाभ्यां सह क्रीडति। अध्यापकः बालकैः सह सम्भाषणं करोति। सम्यक्, धन्यवादः।
अग्रे घनश्याम महोदय। राम राम महोदय। राम राम राम। बालकाय बालकाभ्यां बालकेभ्यः रामः बालकाय पुस्तकं ददाति। अग्रे बालकाभ्यां। घनश्याम बालकाभ्यां फलं ददाति। बालकेभ्यः जनः बालकेभ्यः प्रीति कुर्वन्ति। अस्तु स्पृहयति इत्यस्मिन् अर्थे स्पृहयति इत्येव स्वीकरोतु। ओके मैडम। जनाः बालकेभ्यः प्रीतिं श्रूयन्ति। अस्तु धन्यवादः महोदय। धन्यवादः। अग्रे हरेश महोदय। नमस्कार महोदय। नमस्ते। पंचमी विभक्ति नो बालकात् बालकाभ्यां बालकेभ्यः। माता बालकात् मैडम यू हैव टू हेल्प मी। अस्तु बालकस्य हस्ते पुस्तकम् अस्ति अथवा सुधाखण्डः अस्ति। सुधाखण्डः पिसक्तौ सुधाखण्डः अस्ति तत् पतति। वाक्यं कथं करोति? सुधाखण्डः बालकात् हस्तेन पतति। अत्र बालकस्य हस्तात् इति भवति। बालकस्य हस्तात् पतति। सुधाखण्डः बालकाभ्यां। अस्तु वाक्यं किञ्चित् परिवर्तयामि महोदय। बालकः बहु किमपि जानाति। सः वेदमन्त्रं जानाति, पुनः भगवद्गीतां जानाति। भवान् तस्मात् पठति। बालकाभ्यां भगवद्गीतां पठामि। बालकाभ्यां भगवद्गीतां पठामि won't be there, no? पठामि शक्यते। बालकाभ्यां ताभ्याम् इत्युक्ते ते पाठकः तौ पाठकौ भवतः अहं छात्रः भवामि तदानीं। बालकेभ्यः क्रीडाङ्गणे खेलन्ति। बालकेभ्यः भिन्नां कलां पठामि। अस्तु एतेषु इतोपि अभ्यासं कुर्मः। धन्यवादः महोदय। धन्यवादः। अस्तु अग्रे प्रणय मिश्रा महोदय।
नमस्ते महोदय। नमस्ते। षष्ठी विभक्तिः बालकस्य बालकयोः बालकानां बालकस्य स्यूते बहु लेखनीम् अस्ति सन्ति। बालकस्य लेखनी सन्ति भवति वा लेखन्यः सन्ति इति? लेखन्यः, yes, लेखन्यः। आम्। बालकस्य स्यूते बहु लेखन्यः सन्ति। आम्। द्वौ बालकयोः क्रीडतः द्वौ बालकयोः क्रीडतः। नो ओके। अहं अत्र सम्बन्धः भवेत्। यस् यस् यस्। बालकयोः नाम किम्? अहं बालकानां पुरस्कारं ददामि। बालकानां कृते पुरस्कारं ददामि। कृते, यस्, बालकानां कृते पुरस्कारं ददामि। सम्यक् महोदय, धन्यवादः। चंद्ररेखा भगिनी। दिस इज सप्तमी विभक्ति बालके बालकयोः बालकेषु बालके हस्ते पुस्तकम् अस्ति। ओके, बालकस्य हस्ते इति सम्यक् भवति। in the hand I wanted to say बालके हस्ते। कस्य हस्तः? बालकस्य हस्तः। in the बालके उत्तमगुणाः सन्ति। ओके, बालके उत्तमाः गुणाः सन्ति। देन बालकयोः हस्तौ पुस्तकानि सन्ति। I made the same mistake. बालकयोः हस्तौ पुस्तकानि सन्ति। बालकयोः स्यूते पुस्तकानि सन्ति। आम्, अत्रापि स्यूते, if I put स्यूते बालकयोः स्यूते स्यूते इत्यस्य स्यूते इत्यत्र सप्तमी विभक्तिः भवति, परन्तु बालकयोः इत्यत्र षष्ठी एव भवति। देन बालकयोः स्यूतयोः पुस्तकानि सन्ति। अवगतं भगिनि, अवगतं किं वक्तुम् इष्यते इति। Then the last one I think, I don't know what to do. Balakayoho, I don't know what to do. In the two boys, then the third one I'm saying Balakeshu Uttamaha Balakaha Ramaha Asti. सम्यक्। Then the second one also I can say Balakayoho Madhye Ramaha Tungaha kya taller means उन्नतः अस्ति। बालकयोः मध्ये रामः उन्नतः अस्ति। सम्यक् भगिनि, थैंक यू। अस्तु, कानिचन वाक्यानि प्रदर्शयामि। वस्तुतः एकवचने अस्माकं बहु सुलभं भवति, वाक्यरचना वा भवतु। पुनः यदा प्रायः सप्तमी विभक्तौ नामपदानि भवन्ति चेत् तदानीं क्लेशम् अनुभवामः। यदि गृहम् इत्यादीनि पदानि भवन्ति तदानीं सुलभं भवति, वाक्यरचना सुलभा भवति। अतः तेषु अस्माभिः अभ्यासः करणीयः। मनस्वी भगिनी। आं भगिनि।
वाक्यानि पठतु। बालकः गच्छति, बालकम् आह्वयतु। बालकेन सह रमेशः नाटके अभिनयति। बालकाय कथापुस्तकं ददातु। तस्मात् बालकात् विना छात्राः न क्रीडन्ति। बालकस्य नाम मिहिरः। बालके उत्तमाः गुणाः सन्ति। अस्तु, धन्यवादः भगिनी। धन्यवादः। तत्र पूर्वं वयं पठितवन्तः विना कुत्र भवति, बहिः कुत्र भवति, अन्तः, पुरतः, पृष्ठतः इत्यादि अंशाः अस्माभिः पठिताः। किम् अव्ययं भवति चेत् का विभक्तिः भवति इत्यादि। इदानीं तद् स्मरन्तः वयम् अनुवादं कुर्मः। प्रथमम् अनुवादवाक्यानि दर्शयामि, निमेषद्वयं ददामि अथवा निमेषत्रयं भवतु, अनुवादं कुर्वन्तु, अनन्तरम् अहं वाक्यानि दर्शयामि। अधुना सर्वेषां हस्तम् अधः करोमि। यदा अनुवादः समाप्यते तदानीं पृच्छामि। अस्तु, कैश्चित् कृतम् अस्ति आदावेव। तत्र अवलोकयन्तु। किम् अवलोकनीयम् इत्युक्ते कर्ता कस्मिन् विभक्तौ अस्ति, कस्यां विभक्तौ अस्ति, पुनः क्रियापदं लट् लकारः वा लृट् वा लङ् लकारः वा इति दृष्ट्वा अनुवादं कुर्वन्तु। प्रायः आङ्ग्लभाषया अनुवादनं सुलभाय भवति इति चिन्तयामि। अस्तु, 13 जनाः हस्तम् उत्तोलितवन्तः। तत्र एकैकस्य एकैकं वाक्यं वक्तुम् अवसरं कल्पयामि, यतोहि सर्वे अपि पठन्तु इति तावदेव। घनश्याम महोदय। राम राम महोदय। रमा गाम आनयति। रमा ब्रिंग्स अ काउ। वयं सर्वे भारत निवासिनः स्म। वी आर ऑल इंडियन रेसिडेंट। त्वं दरिद्रान् प्रति दयां कुरु। यू डू पिटी टुवर्ड्स पुअर्स। केचित् बालकाः तत्र तिष्ठन्ति। Some boys are waiting there. Satputraha pitaro sevante. Good sons take care of their parents. अस्तु, धन्यवादः महोदय। धन्यवादः। अनुवादः इत्युक्ते ट्रान्स्लेशन् इति अर्थः। यथा संस्कृतभाषायां पर्यायपदानि भवन्ति, तथा आङ्ग्लभाषायामपि भवन्ति एव निश्चयेन। कस्यचित् वाक्यं तस्यैव सिनोनिम् इत्यादि भवेत्, तत्र क्लेशः नास्ति।
परन्तु वाक्यरचनायां विभक्ति इत्यादि परिवर्तनं यथा न भवेत् तथा अवधानं दातव्यम्। वाक्यानि दर्शयामि। ज्योतिलक्ष्मी भगिनी। आं भगिनि। पठनीयं वा? आम्। रमा गाम् आनयति। रमा brings a cow. वयं सर्वे भारतनिवासिनः स्मः। We are all residents of India. त्वं दरिद्रान् प्रति दयां कुरु. You must show compassion towards the poor. केचित् बालकाः तत्र तिष्ठन्ति. Some boys stand there. सत्पुत्राः पितरौ सेवन्ते. Good children serve their parents. अस्तु, धन्यवादः भगिनी। अत्र दरिद्रान् इति अस्ति, पुअर्स् इत्यपि शक्यते अथवा पुअर् पीपल् इत्यपि स्वीकर्तुं शक्नुमः। अत्र कदाचित् तिष्ठन्ति इति क्रियापदस्य वासः इत्यपि कदाचित् यदा उपसर्गः योज्यते अधितिष्ठति इति क्रियापदमस्ति चेत् स्टेयिङ्ग् इति अर्थः भवति। केवलं तिष्ठति अथवा तिष्ठन्ति इति अस्ति चेत् स्टाण्ड् इति अर्थः भवति। अस्तु, अग्रे दर्शयामि। सर्वेपि कृत्वा आगतवन्तः वा? एकं निमेषं ददामि। पूर्वस्मिन् वाक्ये पुत्रः इत्यस्य अर्थः सन् इति आसीत्। शक्यते, स्वीकर्तुं शक्यते। केचित् इति बहुवचनं, तत्र चित् चन इति कश्चन प्रयोगः अस्ति प्रयोगः स्लैड् मध्ये। कः कौ के इति प्रथमा विभक्तिः। चित् प्रयोगं यदा कुर्मः अथवा यदा प्रयुञ्ज्महे तदानीं कः प्लस् चित् इति अस्ति चेत् कश्चित् इति भवति। कौचित्, कः कौ के, कश्चित् कौचित् केचित् इति चित् प्रयोगे रूपाणि एवं भवति। अस्तु, द्वितीयस्य अभ्यासं कृष्णमूर्ति महोदय। Boys are playing in the ground. Balakaha क्रीडाङ्गणं क्रीडन्ति। In the ground इति अस्ति। क्रीडाङ्गणे क्रीडन्ति। सम्यक्। हिमालय पर्वतः भारतस्य उत्तरे अस्ति।
वयं पाठशालां गच्छामः। तत्र वी बोत् इति अस्ति। ओ सारी, आवां पाठशालां गच्छावः। सम्यक्। किमर्थं मूढकः पुत्रः प्रयोजनम्? अस्तु, अग्रे पश्यामः। You are all coming to my house. यूयं मम गृहम् आगच्छत। अस्तु, धन्यवादः महोदय। धन्यवादः। राम राम। वाक्यानि पश्यामः। अत्र इन्द इति यदा भवति तदानीं सर्वदा सप्तमी विभक्तिः एव भवेत्। इन्, एट् अथवा अमाङ्ग् इति यदा भवन्ति, यथा पूर्वं भगिन्या उक्तं बालकेषु रामः उत्तमः बालकः, तत्र अमाङ्ग् द बाय्स् इति भवति। तथा पुनः द्वितीये वाक्ये तत्र दिक् शब्दः स्त्रीलिङ्गे अस्ति। यदि दिशः निर्देशः क्रियते तर्हि उत्तरस्यां दिशि, उत्तरे इत्यपि सम्यक् एव, परन्तु उत्तरस्यां दिशि इति यदि अनुवादं कुर्मः इतोपि समीचीनम् इति भासते। अत्र सर्वदा अनुवादकरणसन्दर्भे कर्तृपदे अवधानं भवेत्। तत्र वी बोत्, सामान्यतया वी इत्येव कदाचित् मनसि भवति चेत् वयम् इति सहजतया भवति एव। अतः सम्यक् अवलोक्य अनुवादं कुर्मः। मूर्खपुत्रेण किं प्रयोजनं? मूढक इत्यपेक्षया मूर्ख इति समीचीनम् इति भासते। अन्तिमं यू आल् आर्, यूयम् इति, त्वं युवां यूयम्, यू बोत् इति भवति चेत् युवां, यू आल् यूयम्। तत्रापि मध्यमपुरुषः, उत्तमपुरुषः, पुनः प्रथमपुरुष, तत्रापि अवधानं भवेत्। हिमाद्रिः इत्यपि समीचीनमेव, हिमालयपर्वतः इत्यपेक्षया। तत्र मूर्खपुत्रस्य इति यदि कुर्मः तर्हि सम्बन्धः भवति। अत्र सम्बन्धः न इष्टः अस्माभिः। एकः तस्मात् प्रयोजनं किम् अस्ति? कश्चन व्यक्तिः अस्ति, तेन किं प्रयोजनम् अस्माभिः इष्यते इति तेन अर्थेन अस्ति। अतः मूर्खपुत्रेण किं प्रयोजनम् इत्येव सम्यक्। यूयं सर्वे इत्यपि शक्यते। यूयं सर्वे मम गृहम् आगच्छत। अत्र गमिष्यामः इति न भवति, यतोहि अत्र फ्यूचर् टेन्स् न सूचितम्। अतः आगच्छत, सः एव आगच्छन्तु इति इन्वैट्, आह्वयन् अस्ति। अस्तु, अग्रिम अभ्यासं प्रति गच्छामः। अत्र एकेपि न कृतवन्तः चेत् कर्तुमिति एकं निमेषं ददामि। ये अवकाशं प्राप्तवन्तः तान् पुनः न प्रक्ष्यामि अहम्।
अत्र सम्यक् लकारः कः अस्ति इति अवलोक्य कुर्वन्तु। ललिता भगिनी। नमस्ते महोदय। नमस्ते। गतसप्ताहे शालावार्षिकोत्सवे छात्राः अनृत्यन्। Last week during the annual function students danced. त्वं यः कुत्र अगच्छः? Where did you go yesterday? बिडालः कांश्चित् मूषकान् अमारयत्. The cat killed a rat, some certain rat. Aham Ganeshotsav sandarbhe modakan akhadam. I ate a modaka, I don't know, during Ganeshotsava, sweets probably. Ishwarasya kripaya mama sarvani papani anashyan. By the grace of God, all my sins were destroyed. Astu Mahadev. Dhanyawad. संस्कृत भाषातः आंग्ल भाषा अनुवादः सुलभः इति चिन्तयामि। वाक्यानि पश्यामः। जयश्री भगिनी। I should read this, is it? हाँ, आम भगिनी। गतसप्ताहे शाला वार्षिकोत्सवे छात्राः अनृत्यन्. The students danced in the last week's school annual day. One can also say that last week students danced in the school's yearly festival. Right? शक्यते। Yes. त्वं यः कुत्र अगच्छ? Where did you go yesterday? बिडालः कांश्चित् मूषकान् अमारयत्. Cat killed some rats. Aham Ganeshotsave sandarbhe modakan akhadam. I ate modak sweetmeats during Ganeshotsava. Ishwarasya krupaya mama sarvani papani anashyan. All my sins were destroyed by the grace of Lord Shiva, Lord Ishvara. धन्यवादः। अत्र कदाचित् वाक्ये विद्यमानानि पदानि इतस्ततः भवितुं शक्यन्ते, परन्तु अर्थः यथा प्रश्नवाक्यं भवति स एव अर्थः तमेव अर्थम् अनूदितवाक्यमपि द्योतयेत्, तथा अनुवादः करणीयः। अस्तु, अग्रे दर्शयामि। अत्र कुत्रापि प्रश्नाः सन्ति वा? गणेशोत्सव सेलिब्रेशन उत्सवः शक्यते, अथवा ड्यूरिंग गणेश फेस्टिवल इत्यपि शक्यते। पूर्वस्मिन् वाक्ये तत्र भारतस्य हिमालयपर्वतः भारतस्य उत्तरभागे अस्ति इत्यपि शक्यते। अस्तु, अग्रे।
आङ्ग्लभाषातः संस्कृतभाषायाम् अनुवादः करणीयः। एकं निमेषं ददामि। प्रवीण महोदय। The king Nala sat on the throne. Nala Nrupatihi Sinhasanam Arohat. We all had gone to Delhi city last year. Vayam sarve gatavarshe Dehalim agacham. The servants served the master well. Sevakaha Swaminam Samyak Asevanta. Sri Rama learned the 4 Vedas from Vasishtha. Sri Ramaha Chaturaha Vedan Vasishtham Prati Apathat. Apathat. You all sat under the tree. Yuyam Vrukshasya Adhaha Upavishat. वाक्यानि पश्यामः। तत्र वसिष्ठं प्रति इत्यत्र वदामि महोदय। तत्र वसिष्ठं प्रति इति वदति चेत् श्रीरामः एव वसिष्ठं पाठितवान् इति अर्थः भवति। अतः वसिष्ठात् सः अपठत् इत्यपि शक्यते। अत्र अध्ययन एतेन अहम् अध्ययित इति उक्तवती, मया वाक्ये दर्शितम्। अपठत् इति शक्यते स्वीकर्तुम्। अमिता भगिनी। अमिता भगिनी। वाक्यानि पठतु भगिनी। The king Nala sat on the throne. Nala Maharajaha Simhasane Upavishat. We all had gone to Delhi city last year. Gata Varshe Vayam Sarve Delhi Nagaram Agachama. Agachama. The servants served the master well. Sevakaha Yajamanam Samyak Asevanta. Sri Rama learned the 4 Vedas from Vasishtha. Sri Ramaha Vasishthat Chaturaha Vedan Adhyaita. You all sat under the tree. Yuyam Sarve Vrikshasya Adaha Upavishata. धन्यवादः भगिनी। धन्यवादः। तत्र यू ऑल उपाविशत मध्यमपुरुषः। पुनः अत्र चतुरः वेदान्। तत्र चत्वारः इति पुल्लिङ्गे, चतस्रः स्त्रीलिङ्गे, चत्वारि इति नपुंसकलिङ्गे भवति। त्रीणितः संख्या तृतीय संख्यातः अन्य अग्रे
अग्रिमाः संख्याः सर्वाः अपि बहुवचनान्ताः एव, नित्यबहुवचने एव भवन्ति तेषां प्रयोगः। अतः पुल्लिङ्गस्य कथं रूपाणि भवन्ति? प्रथमा विभक्तौ चत्वारः, द्वितीया बहुवचने चतुरः, चतुरैः, चतुरे, वदामि अनन्तरं। तथा रूपाणि भवन्ति। अत्र चतुरान् इति भवति। पुनः अत्र प्रथमे वाक्ये sat on the throne सर्वदा पूर्वमेव उक्तम् in, on, among इत्यादि यत्र भवन्ति तदानीं सप्तमी विभक्तिः एव स्वीकरणीया भवति। कदाचित् उदाहरणार्थं there is a book on the table इति वदामः। उत्पीठिकायां पुस्तकम् अस्ति, अथवा कदाचित् उत्पीठिकायाः उपरि इत्यपि केचन वदन्ति। तत्र मातृभाषा प्रयोगः अपि भवति क्वचित् स्थानेषु। यथाशक्ति मातृभाषा प्रभावः अनुवादकरणसन्दर्भे निवारणीयः। देहल्याम् इत्यपि शक्यते। देहली, देहलीम् इति शक्यते, देहल्याम् इति मास्तु। यतः तं नगरं वयं गच्छामः, अतः देहलीं अगच्छाम इत्यपि शक्यते। मया यथा उक्तं पूर्वं मातृभाषा प्रयोगः भवति इति। सिंहासने सः वयं आसन्दस्य उपरि न उपविशामः। यदा उपविशामः आसन्दे उपविशामः खलु, तथैव सिंहासने उपाविशत्। यजमानम् इत्यत्र पर्यायपदानि उपयोक्तुं शक्यन्ते, क्लेशः नास्ति। उपाविशत् इत्यत्र द्वित्र प्रथमे पुनः पञ्चमे वाक्ये लङ्लकारः अस्ति, अतः लङ्लकाराधारेण वाक्यं भवेत्। उपविशति इति लट्लकारः, उपाविशत् पञ्चमे वाक्ये वृक्षस्य अधः इत्येव सम्यक्। अधस्तात् इति शुद्धम् इति न भासते। अध्ययित इत्यस्य अर्थः अपठत् इत्येव अर्थः। चतुरः विषये अनन्तरं वदामि। एकवारम् एतत् समापयामः, अनन्तरं कथयामि। पठितवान् इत्यपि शक्यते। पठितवान् इत्यत्र तत्र तवतु प्रत्ययः भवति। तवतु प्रत्ययः अपि भूतकालमेव सूचयति। तथापि वयं लकारं यदा पठामः तदानीं तेषां प्रयोगः एव उत्तमः इति भासते। दोषः नास्ति पठितवान् इत्यत्र। अग्रे
शांता भगिनी। हरि ओम्। हरि ओम्। यूयम् अखिलजनेत्रीं मैत्रीं भजता। You all pray for the welfare of the world. Mekhaha kale varshandu. Let the clouds rain on time. He Kaundeya daridran phara Ishware dhanam ma prayacha. O Kaundeya, look after the poor. Do not beg to God for wealth. Sarve kalyana margam grihanandu. Let all accept the path of welfare. Vayam jivane sukham labhamahe. Let us get happiness in life. अस्तु, सम्यक् भगिनी, धन्यवादः। धन्यवादः। उत्तराणि पश्यामः। ललिता भगिनी, वाक्यानि पठतु। यूयम् अखिल हृज्जेत्रीं मैत्रीं भजत. You all resort to friendship which conquers all hearts. Meghaha kale varshantu. Let the clouds shower on time. He Kaunteya daridran bhara Ishware dhanam ma prayacha. He Kaunteya, support the poor, do not spend money on Lord Ishwara. Sarve kalyana margam grinhantu. All should take good way. Vayam jivane sukham labhamahe. May we attain happiness in life. धन्यवादः। धन्यवादः। प्रयच्छ इत्युक्ते कुत्र? प्रयच्छ, मा प्रयच्छ। हा, यच्छ इत्यस्य ददातु इति अर्थः। प्र इति उपसर्गः, मा इत्यस्य न मास्तु न स्पेंड इति। आम् आम्, नॉट गिव। नॉट। अस्तु भगिनि, धन्यवादः। अस्तु, धन्यवादः। तत्र मा न इति एतानि निषेधार्थकानि भवन्ति। इत्युक्ते एतत् कार्यं न करणीयम् इति निषेधं सूचयन्ति। मा कुरु, तत्र मा कुरु धनजन यौवनम् इत्यादि स्तोत्रेषु अपि वयं द्रष्टुं शक्नुमः। पुनश्च उपनिषदि अपि ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीताः मा गृधः कस्य स्विद्धनम्। तत्र अन्येषां धनं यद् तत्र भवतः आशा तथा न भवेत् इति तथा अर्थः भवति। मा निषेधः तत्रापि। अग्रे चंद्ररेखा भगिनी। Let the students do their work daily. Chhatraha pratidinam tesham karyam kurvantu. Let us achieve good in our life. Vayam asmakam jivane mangalam athva kalyanam labhamahai. You all perform sandhya vandanam every day. Yuyam sarve pratidinam sandhya vandanam akuruta. Let the people worship God. Janaha Ishwaram Archantu. Let the soldiers protect our motherland. Sainikaha Asmakam Matrubhumim Rakshantu.
अस्तु, धन्यवादः भगिनी। Thank you. वैष्णवी भगिनी। नमो नमः भगिनी। नमो नमः। वाक्यानि पठतु। हाँ, let the students do their work daily. छात्राः प्रतिदिनं स्वकार्यं कुर्वन्तु. Let us achieve good in our life. वयं जीवने उत्तमं साधयामहे. You all perform Sandhya Vandanam every day. यूयं प्रतिदिनं Sandhya Vandanam kuruta. Let the people worship God. Janaha Devam Pujayantu. Let the soldiers protect our motherland. Sainikaha Matrubhumi Desham Rakshantu. अस्तु, धन्यवादः भगिनी। धन्यवादः। अत्र मदर्लैंड मातृभूमिम् अथवा देशम् इति उभयं यत्किमपि स्वीकर्तुं शक्नुवन्ति। प्रतिदिनं स्वकार्यम् इत्यपि शक्यते, तेषां कार्यम् इत्यपि शक्यते। तेषाम् इत्यनेन छात्राः इत्यत्र बहुवचनम् अस्ति, तदपि सूचितं भवति। अत्र साधयामः अचीव इत्यस्मिन् अर्थे अस्ति। अत्र लोट् लकारः स्वीकृतः। तृतीये वाक्ये भवन्तः प्रतिदिनं कुर्वन्तु इति तत्र लट् लकारः एव श्रूयते, अतः कुरुत इत्येव स्वीकृतम्। वर्षिप् इत्यस्मिन् अर्थे पूज धातुः अपि स्वीकर्तुं शक्यः, वन्द् धातुः अपि स्वीकर्तुं शक्यः। आम्, वयम् अस्माकं जीवने इत्यपि शक्यते। तत्र प्रतिदिने इति न भवति, प्रतिदिनम् इत्येव शुद्धम्। आम्, पञ्चमे वाक्ये अपि सैनिकाः अस्माकं देशं रक्षन्तु, तदपि समीचीनमेव, दोषः नास्ति। अस्तु, अग्रे। ये न अनूदितवन्तः ते एकेन निमेषेण तत् कार्यं साधयितुं शक्नुवन्ति। लीना भगिनी। राम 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 भगिनी। राम राम राम। सीता रामेण सह वनम् अगच्छत्। सीता went to the forest with Ram.
देवदत्तः नयनाभ्याम् अन्धः अस्ति. Devdatta is blind by eyes. देवालयं परितः जनानां सम्मर्दः वर्तते. There is crowd around the temple. आसनं विना अतिथिः कथम् उपविशति? How can a guest sit without a seat? सम्यक् भगिनी, उत्तराणि पश्यामः. नरसिंहन् महोदय. महोदय, सीता रामेण सह वनम् अगच्छत्. सीता went to forest with Rama. देवदत्तः नयनाभ्याम् अन्धः अस्ति. Devadatta is blind in both eyes. देवालयं परितः जनानां सम्मर्दः वर्तते. There is crowd of people around the temple. Asanam vina atiti katam upavishati. How the guest can sit without a seat. धन्यवादः महोदय. धन्यवादः. अत्र वयं पूर्वं पठितवन्तः परितः विना सह इति यत्र भवति तत्र का विभक्तिः उपयोक्तव्या इति वयं पठितवन्तः. तदाधारेण वाक्यरचना करणीया. अत्र नयनाभ्याम् इत्यत्र द्विवचनमस्ति. बै बोत् ऐस् इति भवेत्. रश् आफ् पीपल् इत्यपेक्षया तत्र जनानां सम्मर्दः ट्राफिक् इत्यस्मिन् अर्थे कदाचित् रश् इति सम्मर्दः इत्युक्ते ट्राफिक् इत्येव. क्रौड् इति स्वीकरणं समीचीनम् इति भासते. नयनाभ्याम् इति तृतीया विभक्तिः द्विवचनं. सम्मर्दः क्रौड अथवा ट्राफिक. अत्रापि अवलोकयन्तु. देवालयं परितः, परितः इति अस्ति, अतः देवालय शब्दस्य द्वितीया विभक्तिः. विना इति अत्र भवति, तत्र द्वितीया तृतीया पञ्चमी विभक्तिः इति उक्तम्. आसनम् इति द्वितीया विभक्तिः. सः इति अत्र भवति, तत्र तृतीया विभक्तिः भवेत् इति पठितवन्तः. अतः रामेण इत्यत्र तृतीया विभक्तिः अस्ति. अग्रे सुकृति महोदय. नमस्ते. महोदय श्रूयते वा? प्रायः भवता यद् उच्यते तद् मया न श्रूयते महोदय.
वाल्यूम् किञ्चित् अधिकं करोतु। अनन्तरम् अवकाशं कल्पयामि। ललिता भगिनी। नमस्ते महोदय। नमस्ते। गृहात् अवकरं मा क्षिपत। Do not throw waste outside the house. Shalam samaya pustakapanaha santi. During the school time, samaya, during school time, there is समया इति अव्ययम्। यदा अव्ययम्। समया इति भवति तदानीं द्वितीया विभक्ति इति पठ्यते। During school time, there is this bookshop. Alam sambhashena tushnim upavishata. Enough of talk, sit soon. Abhat tushnim is doubtful. Quietly. Subhadram ubhayataha Sri Krishna Balaramo tishtataha. On either sides of Subhadra, Sri Krishna and Balarama are standing. Astu. धन्यवादः भगिनी। धन्यवादः। उत्तराणि पश्यामः। सुकृत् महोदय, अधुना पठितुं शक्यते वा? न श्रूयते महोदय। अधुनापि न श्रूयते। भवान् भाषमाणः अस्ति परन्तु श्रोतुम् असमर्थाः। एकवारं हेडफोन पुनः वॉल्यूम एकवारं चेक करोतु। न श्रूयते। वीणा भगिनी। महोदय, प्रश्नः अस्ति चेत् तत्र टङ्कयतु। वदामि वा पठामि वा भगिनी? आं, पठतु भगिनी। गृहात् बहिः अवकरं मा क्षिपत. Do not throw garbage out of the house. शालां समया पुस्तकापणाः सन्ति. There are bookstalls near the school. अलं सम्भाषणेन तूष्णीम् उपविशत. Stop talking. Sit quietly. Subhadram ubhayatah Sri Krishna Balaramo tishtatah. Sri Krishna and Balarama stand on either side of Subhadra. धन्यवादः भगिनी। धन्यवादः भगिनी। अत्र वाक्ये अलम् इति किञ्चित् पदं नूतनतया शृण्वन्तः स्मः। अलम् इति यदा भवति तदानीं तस्मात् अनन्तरं सम्भाषणेन इति अस्ति। तृतीया विभक्तिः भवति। अलं भोजनेन, अलं कोलाहलेन, अलं रोदनेन इति भवति। अलम् इत्यस्य तत् पर्याप्तम् इति अर्थः भवति। अतः स्टॉप इति स्वीकृतम्। आं, शक्यते। पुस्तकापणाः, आपणशब्दः शॉप्स इत्यस्मिन् अर्थे। बुक शॉप्स इत्यपि शक्यते। तूष्णीम् इत्युक्ते थर्स्ट इति अर्थः नास्ति। थर्स्ट इत्यस्मिन् अर्थे तृषा, तृष्णा इति अस्ति। तूष्णीम् इत्युक्ते सैलेंटली, क्वाइटली
इति अर्थः। आम्, सम्भाषणेन इति तृतीया विभक्तिः। अलम् इत्युक्ते स्टाप् इति अर्थः, परन्तु अलम् इति यदा भवति तदानीं तृतीया विभक्तिः एव उपयोक्तव्या। पर्याप्तम् इत्यस्मिन् अर्थे एनफ् इति यद्यपि वयं प्रयोगं कुर्मः, परन्तु अत्र अलम् इत्यनेन तत् कार्यम् अग्रे न करोतु, स्थगयतु इति सूचयामः। अतः स्टाप् इत्येव सम्यक् इति भाति। अत्र समयः तस्य समय इत्युक्ते अत्र नियर् इति अर्थः। समय, निकष, समीपम् इत्यनेन नियर् इति अर्थः। समयः इति यः अस्ति सः टैम्, समयं सूचयति। अतः समयः, समय अर्थस्य व्यत्यासम् अवगच्छन्तु। समयः टैम् इति यदस्ति तत् सूचयति, समय नियर् इति सूचयति। Standing on either side of Subhadra इत्यपि शक्यते, दोषः नास्ति। शालां निकष इति अस्ति खलु, अतः नियर् द स्कूल। शालां समय इति अस्ति, अतः नियर् द स्कूल। अस्तु, अग्रे प्रायः अन्तिमः अभ्यासः इति चिन्तयामि। लीना भगिनी, लीना भगिनी, प्रवीण महोदय। देवदत्ता writes with a pen. देवदत्तः लेखन्या लिखति. Salutations to Sita and Ram. Sita Ramaya Namaha. There is a park near my house. Mama Gruham Nikasha Vatika Asti. Stop worrying. By God's grace, you will be happy. Chintam ma kuru Deva Krupaya Sukhinah Bhava. अस्तु, वाक्यानि पश्यामः। प्रकाश मोहिनी भगिनी। देवदत्ता writes with a pen. देवदत्ता लेखन्या लिखति. Salutations to Sita and Ram. Sita Ramabhyam Namaha. We can also write Sitaye Ramaye Cha Namaha. तथापि शक्यते, परन्तु अत्र द्वयोः अपि नाम एकस्मिन्नेव वाक्ये अस्ति इति कारणतः द्विवचनप्रयोगमेव कुर्मः। There is a park near my house. Mam griham niksha udyanam vartate. Samaya also we can write niksha. समया इत्यपि शक्यते। आम्, समया, समीपम्।
Stop worrying. By God's grace, you will be happy. Alam chintaya devasya kripya tvam santushta bhavasi. धन्यवादः भगिनी। अत्र तृतीया विभक्तिः इन्स्ट्रुमेण्टल् केस् इति वयम् आङ्ग्लभाषायां जानीमः। अतः लेखनी इति किम् एकं लेखितुम् एकं साधनं भवति लेखनी। अतः लेखन्या इति तृतीया विभक्तिः भवति। लेखन्या, देवदत्तः लेखन्या लिखति। अत्र यथाशक्ति संस्कृते यत्र समस्तपदं कर्तुं शक्नुमः तत्र समस्तपदं करणीयमेव। अतः सीतारामाभ्याम् इति द्विवचनं। तत्र यदि वाक्यं पदशः विभागं कुर्मः चेत् सीतायै नमः रामाय नमः इत्येव भवति। परन्तु सीतारामाभ्यां, सीता एंड रामा इति उक्तमिति कारणतः सीतारामाभ्याम् इति द्विवचन प्रयोगः। मम गृहं निकष अथवा मम गृहं समया उद्यानं वर्तते। वाटिका इत्यपि शक्यते। कदाचित् वाटिका इत्यनेन क्षेत्रं फील्ड इति अर्थं क्वचित् स्वीक्रियते। अतः उद्यानम् इति मया स्वीकृतम्। स्टॉप वरीइंग, अलं चिन्तया। अतः तत्र मया पूर्वं एनफ इति न स्वीकृतम्। अलं चिन्तया, चिन्तां मा कुरु इत्येव अर्थः। देवस्य कृपया त्वं सन्तुष्टः भवसि। यु इति अस्ति, अतः मध्यमपुरुषप्रयोगः त्वम्। प्रसन्नः भविष्यसि शक्यते, भविष्यसि इति भवेत्। आम्, वरी इत्यस्य अर्थः चिन्ता इति खलु। विषादः तत्र खेदः, सैड इत्यस्मिन् अर्थे विषादः इति शक्यते। आम्, आम्, पञ्चमे लृट् लकारः भविष्यत्कालः समीकरिष्यामि। अस्ति तृतीये वाक्ये मम गृहं निकष उद्यानम् अस्ति इत्यपि शक्यते। वर्तते इत्यपि समानः एव अर्थः। फॉर्म कृते क्षेत्रं, क्षेत्रं वाटिका इत्यपि क्वचित् श्रूयते। उभयमपि स्वीकर्तुं शक्यते। अस्तु, अग्रे वैष्णवी भगिनी। नमो नमः भगिनी। नमो नमः। आश्रमं परितः बहूनि वृक्षाणि सन्ति। सचिवम् उभयतः रक्षकाः तिष्ठन्ति। गृहस्य बहिः क्षिप्तान् भोजनस्य परितः शुनकाः सन्ति। प्रकाशस्य विना छात्राः कथं पठन्ति? अस्तु, अहम् अत्रैव किञ्चित् पृच्छामि भगिनी भवतीं। वृक्षः इति पुल्लिङ्गः वा नपुंसकलिङ्गः वा? वृक्षः पुल्लिङ्गः। तर्हि वृक्षाणि इति भवति वा? वृक्षस्य परितः वृक्ष बहूनि वृक्षाणि, बहवः वृक्षाः इति भवेत्। ओके। अन्तिमवाक्ये विदौट् विना इति यत्र भवति तदानीं का विभक्तिः भवति? काः विभक्तयः? द्वितीया, तृतीया, पञ्चमी। तर्हि
प्रकाशः इत्यस्य प्रकाशं विना न? प्रकाशात् विना प्रकाशया प्रकाशेन विना विना। अस्तु, ठीक है ओके सम्यक्, धन्यवादः भगिनि धन्यवादः। वाक्यानि पश्यामः। प्रवीण महोदय। Many kinds of trees are there around ashrama. Ashramam paritah anekavidaah vrukshaah santi. Guards are standing on either side of the minister. Mantrinam paritah rakshaka bhataah santi. Dogs gather around the food thrown out of the house. Gruhat bahihi kshiptam bhojanam paritah shunakaah bhavishyanti. How can the students study without light? Deepena prakashena vina chhatraha katham patishyanti. अत्र सप्तमे वाक्ये अहं किञ्चित् भिन्नः प्रयोगः कर्तुमस्ति। गृहात् बहिः क्षिप्यमाणम् अन्नं परितः श्वानाः आगच्छन्ति इति सम्यक् अस्ति वा? अत्र already have thrown the food, no? क्षिप्यमाणम् अन्नम् इति सम्यक् अस्ति वा? क्षिप्यमानम् इत्यनेन भवान् अग्रे क्षिपति इति अर्थः भवति कदाचित्। अतः क्षिप्तम् इति साधु इति भासते। धन्यवादः महोदय। नमो नमः। हाँ, विविधाः वृक्षाः इत्यपि शक्यते। अत्र अन्तिमे वाक्ये प्रकाशं विना तत्र लाइट इत्यनेन कदाचित् दीपः अपि स्वीकर्तुं शक्यः, प्रकाशः इत्यपि स्वीकर्तुं शक्यः। विभक्तिः या कापि भवितुं शक्यते, इत्युक्ते द्वितीया विभक्तिः दीपं विना, दीपेन विना, दीपात् विना, या कापि स्वीकर्तुं शक्या। एकक्षणम्। अनेकविधाः वृक्षाः उभयतः परितः इत्यत्र कथम् इति प्रश्नः अस्ति। आम्, उभयतः इति इत्येव भवतु, तत् परिवर्तयिष्यामि। मन्त्रिणाम् उभयतः रक्षकभटाः सन्ति। रक्षकभटाः भटाः इत्युक्ते गार्ड, भटः गार्ड, भटाः इति प्लूरल। मन्त्री इति नकारान्त शब्दः, अतः मन्त्रिणं परितः इति द्वितीया विभक्तिः भवति। तत्र सप्तमे वाक्ये शुनकाः
भविष्यन्ति अथवा शुनकाः समागच्छन्ति इत्यपि शक्यते। पठिष्यन्ति इत्यत्र पठितुं शक्ष्यन्ति इत्यपि कर्तुं शक्यते। प्रायः प्रश्नाः तत्र किमर्थं रक्षकभटः इति शब्दः मया स्वीकृतः इति चेत् कदाचित् भटः इत्यनेन सेवकः भटः भृत्यः इत्यनेन राजभटः इति काव्येषु तथा श्रूयते। तेन राज्ञः सेवकः इति अर्थः भवति। अतः मया अत्र रक्षकभटः इति शब्दं स्वीकृतं। तेन यः मन्त्रिणं रक्षति सः इति द्योत्यते। रक्षकाः सन्ति इत्यपि भवति, तदपि उपयोक्तुं शक्नुवन्ति। पुनः सप्तमे वाक्ये मिलन्ति इति मास्तु। मिलन्ति इति तथा तत्र मेलनम् इति अत्र सम्यक् न भवति इति भासते। अस्तु।